ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 19 श्लोका 9। ततः च ते ततः च ते ततश्च ते ततश्च ते भूतलरोधिनः तरून् भूतलरोधिनः तरून् भूतलोरोधिनस्तरून् भूतलोरोधिनस्तरून् ततश्च ते भूतलोरोधिनस्तरून् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तः क्रुधा दहन्तः द्रुहिणेन वारिताः द्रुहिणेन वारिताः क्रुधा दहन्तो द्रुहिणेन वारिताः क्रुधा दहन्तो द्रुहिणेन वारिताः ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैः च दत्तां तनयां द्रुमैः च दत्तां तनयां द्रुमैश्च दत्तां तनयां द्रुमैश्च दत्तां तनयाम् अवाप्यताम् अवाप्यताम् द्रुमैश्च दत्तां तनयाम् अवाप्यताम् द्रुमैश्च दत्तां तनयाम् अवाप्यताम् त्वत् उक्तकालं त्वत् उक्तकालं त्वदुक्तकालं त्वदुक्तकालं सुखिनः अभिरेमिरे सुखिनः अभिरेमिरे सुखिनोभिरेमिरे सुखिनोभिरेमिरे त्वदुक्तकालं सुखिनोभिरेमिरे त्वदुक्तकालं सुखिनोभिरेमिरे द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे।